ओम श्री गुरुभ्यो नमः। हरि ओम। प्राक्कक्षायां मीमांसकमते दोषः न भवति। अभिहितत्वस्य परिष्कारः अभिहितत्व कर्तृ अभिहितत्वं कर्तृ अनभिहितत्वमिति उक्त्वा तत्र पूर्वोक्तेषु सर्वेषु स्थलेषु प्रथमोपपादनं कर्तुं शक्यते इत्यंशः निरूपितः। तत्र इदानीं व्याख्यानं। ननु नैयायिकस्य इव कृतिशक्तिवादिनः तवापि मते सा न घटते एव। तथा च न ह्युभयाश्रयं दोषम् एकश्चोद्यः अविचारयन् इति न्यायापातः इत्यतः अस्मन्मते तु इति। नैयायिकस्य यथा नैयायिकाः यथा कृतिशक्तिवादिनः तद्वत् भवान् मीमांसकः अपि कृतिशक्तिवादी अस्ति। मीमांसकाः अपि कृतिशक्तिवादिनः वर्तन्ते। नैयायिकमते यदि बोधकत्वम् इत्यादि व्यवस्था उपपादयितुं यदि न शक्यते, कर्तृभ्यधानम् अनभ्यधानम् इत्यादि व्यवस्था यदि उपपादयितुं शक्यते, तर्हि भवतापि न शक्यते। यतोहि भवानपि कृतवेव शक्तिमिति स्वीकरोति। तस्मात् कृतिशक्तिवादिनः तवापि मते सा न घटते, सा व्यवस्था न घटते इति एव। तथा च न ह्युभयाश्रयन् दोषम् एकश्चोद्यः अविचारयन्। उभयाश्रयन् दोषम् उभयस्मिन्नपि पक्षे यत्र यः दोषः वर्तते तन् दोषम् एकः अविचारयन् न चोद्यः। तत्र नाम तादृशविचारमकृत्वा सः दोषः न उद्घाटनीयः इत्येव। अतः यत्र उभयोः समो दोषः नैकः कश्चन पर्यनियोक्तव्यः इत्येवं तत्र नियमः अस्ति। नैयायिकेन यदि अयम् अंशः उपपादयितुं न शक्यते, भवतामपि न शक्यते चेत् भवान् नैयायिकं कथं दूषयितुं प्रभवति इत्यभिप्रायः। अतः उच्यते अस्मन्मते तु इति। तुशब्दः नैयायिकमताद् विशेषसूचनाय। तुशब्दः नैयायिकमतापेक्षया वैलक्षण्यमस्ति अत्र। नैयायिकोक्तिरीत्या इति नास्ति, अत्र अन्यथापि अस्माकं भवति इत्येवं वैलक्षण्यद्योतनाय तुशब्दः अस्मन्मते तु इति। भावनवाचित्वे इति सत्यपि इति सत्यपि भावनावाचित्वे इत्यस्ति। क्रियाविवरणात् लाघवाच्च तद्वाचित्वे सत्यपि इत्यर्थः। तत्र पचति इत्यस्य पाकं करोति इति क्रियाविवरणमस्ति, अतः कृतिवाचकत्वमिति स्वीक्रियते। लाघवमप्यस्ति। कृतिवाचित्वे एतत् कृतित्वं शक्यतावच्छेदकमिति लाघवं जातिः भवति इति कृत्वा लाघवम्, अतः अपि कृतिवाचित्वम् इति स्वीक्रियते। तथा चेदपि विशेषमेव आह वक्ष्यमाणरीत्या इत्येवं। किं वक्ष्यमाणरीत्या इति चेत् नन्विधम् आख्यातस्य कृतिवाचिनः कर्तृलक्षकत्वे सिद्धेत् तत्रैव तु प्रमाणाभावः इत्यादि ग्रन्थेन इत्यर्थः। यद् भावनावाचित्वे सत्यपि कर्तरिलक्षणा स्वीक्रियते वक्ष्यमाणरीत्या इत्येवं। को उच्यते इदम् अग्रे कर्तृलक्षणवादग्रन्थः एव अस्ति। तस्मिन् ग्रन्थः नाम एकं प्रकरणमेव अस्ति अस्मिन्नेव रहस्ये। तत्र उच्यते नन्विधम् आख्यातस्य कृतिवाचिनः कर्तृलक्षकत्वे सिद्धेत् तत्रैव प्रमाणं नास्ति इत्येवम् उक्त्वा प्रमाणं प्रदर्श्यते। तत्र तस्मिन् ग्रन्थे अयमंशः निरूप्यते। लक्षणा किमर्थं स्वीक्रियते इत्याद्यंशः निरूप्यते। कर्त्रादेः इत्यादिपदेन कर्मणः ग्रहणं। कर्त्रादेर्लक्षण आदिशब्देन कर्म भावः स्वीक्रियते। लक्षणया अभिधानादिति। तथा च पचति तण्डुलं चैत्रः इत्यत्र तिङा कर्तुः, पच्यते तण्डुलश्चैत्रेण इत्यत्र कर्मणश्च अभिधानात् प्रथमा सिद्ध्यति, तृतीया द्वितीये न प्रवर्तेते। पचति तण्डुलं चैत्रः, पचति इत्यस्मिन् स्थले कर्तुः लक्षणम् अस्ति, अतः कर्तृभिधानमस्ति। अभिधानमस्ति इति कृत्वा चैत्रः इति प्रथमः भवति, तृतीया न भवति। कर्मणः अभिधानं नास्ति इति कृत्वा तण्डुलमिति द्वितीया।
पच्यते तण्डुलश्चैत्रेण इत्यस्मिन् स्थले तु पच्यते इति कर्माख्यातेन कर्मणः अभिधानं लक्षणया अभिधानमस्ति इति तण्डुलपदादनन्तरं प्रथमा भवति, द्वितीया न भवति। कर्तुः अत्र अभिधानं नास्ति पच्यते इत्यत्र कर्माख्यातस्थले कर्तुरभिधानं नास्ति इति कृत्वा चैत्रेण इत्यत्र कर्तरि तृतीया भवति, प्रथमा न भवति। इत्येवं या व्यवस्था सा अध्ययनम् उपपादयितुं शक्यते इत्येवम्। तृतीया द्वितीये न प्रवर्तेते। नैयायिकमते तु एवं वक्तुमशक्यं। किमर्थं? तन्मते शक्त्या लक्षणया वा कर्तृकर्मणोः तिङा अबोधनात्। अतः नैयायिकेन एतादृशकर्तृ अभिधानमनभिधानं कर्मणः अभिधानमनभिधानम् इत्यादि वक्तुं न शक्यते, तिङा तद् नैव बुध्यते इति कृत्वा। इत्येवं प्रथमतः तिङ्स्थले निरूपणं कृतम्। इदानीं कृदादिविषयाः कृत्प्रत्ययेन साम्प्रतमिति निपातेन च इति अत्रापि दोषः आपादितः परपक्षे नैयायिकपक्षे। अतः स्वमते तत्र नास्ति इति वक्तव्यं। तस्मात् कृत्प्रत्ययस्थले साम्प्रतमिति निपातस्थले च मम दोषो नास्ति। सर्वत्र प्रथमोपपत्तिः इत्यत्र तत्र चैत्रः पाचकः इत्यत्र विषवृक्षोऽपि संवर्ध्य इत्यादौ सर्वत्र प्रथमोपपत्तिः। सर्वत्र नाम पूर्वं किं किं स्थलं स्वीकृतं तत्सर्वम् उच्यते। चैत्रः पाचकः, विषवृक्षः अपि संवर्ध्य इत्येवं तत्र प्रथम उपपादयितुं शक्यते। ननु साम्प्रतशब्दस्य कर्मार्थकत्वे किं मानम्? अतः योग्येत्यर्थकेन। पाचकः इत्यत्र णुल् प्रत्ययेन कर्ता बुध्यते, इदं तु ज्ञायते, कर्तरि कृते इत्यस्ति। अनन्तरं पक्वः ओदनः इत्यादौ तत्र तयोरेव कृत्यक्तखलर्थाः इत्यनेन क्तप्रत्ययस्य कर्मार्थकत्वमपि ज्ञातुं शक्यते, कर्मबोधकत्वमपि। परन्तु इदानीं साम्प्रतमिति शब्दस्य कर्मार्थकत्वम् इति कथं? तत्तु अव्ययं किल इति चेत् तत्र उच्यते योग्यः इत्यर्थकेन इत्येवम्। अतः तत्र साम्प्रतं युज्यते इत्येवम् अर्थः। तत्र युज्यते इति कर्मणि प्रयोगे अस्ति। तर्हि साम्प्रतमित्यस्यापि कर्मबोधकत्वं सम्भवति इत्यभिप्रायः। यत् नैयायिकमते अन्ते दूषणमुक्तमासीत्, चैत्रः इव मैत्रो गच्छति इति, तस्मिन् स्थले स्वमते कथम् इति निरूप्यते। इव शब्दयोगे उपमानवाचकात् प्रथमायाः उपपत्तिं दर्शयति। उपमानवाचकः नाम चैत्रः इव मैत्रो गच्छति इत्यत्र चैत्रशब्दादनन्तरं चैत्रः इवेति, चैत्रः इव मैत्रो गच्छति इत्यादौ अपि इत्यर्थः। ननु आख्यातरहिते कथं तदभिधानमतः चन्द्रैव मुखं चैत्रः इव मैत्रो गच्छति इत्यस्मिन् स्थले गच्छति पदसमभिव्याहार इव शब्देन गमनकर्तृत्वं बुध्यते, गमनकर्तृत्वरूपं सादृश्यं बुध्यते इत्युक्तं। क्वचित् तिङन्तप्रयोगः एव न भवति, चन्द्रः इव मुखम् इत्यादौ, तत्र का गतिः इति जिज्ञासायाम् उच्यते। अस्ति इत्याख्यातम् अध्याह्रियते। कर्त्राद्यभिधानमिति। एवञ्च कर्त्राद्यभिधान अनभिधाने एव प्रथमातृतीयादिप्रयोजके न तु सङ्ख्याभिधानानभिधाने निरुक्तदोषापत्तेः। अतः इदमेव स्वीकार्यं। कर्त्रभिधानं प्रथमाप्रयोजकं, कर्त्राद्यनभिधानं तृतीयादिप्रयोजकम् इत्येवं स्वीकार्यं। सङ्ख्याभिधानमनभिधानमित्यादि तिङुपात्तसङ्ख्याभिधानमित्यादि न ग्राह्यं। तत् कृत् निपातादिस्थले न घटते इत्येवं। निरुक्तदोषापत्तेः कृत् निपातस्थले इव इत्यादिषु स्थलेषु न घटते। अन्यतरत्वम् उच्यते चेत् अन्यतरत्वस्य दुर्ज्ञेयत्वाच्च इति भावः। अन्यतरत्वम् उच्यते चेदपि इव शब्दस्थले श्रमः अस्ति, पुञ्च तद् दुर्ज्ञेयं भवति इत्येवम्। एतदेव समर्थयति अत एवेति। अत एव अन्यस्मिन्नपि स्थले इत्येवम् अभिप्रायेण तन्निरूप्यते। अत एवेति निरुक्तरीत्या आश्रयणादेव। अत्र यथा कर्तृबोधकत्वम् इत्यादि स्वीकृतं, तद्वशात् अन्यत्रापि अस्माभिः उपपादयितुं शक्यते त्वाप्रत्ययस्थले। समानकर्तृकयोः पूर्वकाले इति शास्त्रबलादाः समानकर्तृकत्वाभिधानादिति।
धातुसम्बन्धे प्रत्ययाः इत्यस्मिन् अधिकारे प्रायः अस्ति समानकर्तृकयोः पूर्वकाले तत्र क्त्वा प्रत्ययविधायकं सूत्रं समानकर्तृकयोः पूर्वकाले क्त्वा प्रत्ययः भवति अतः समानकर्तृकत्वं क्त्वा प्रत्ययस्य अर्थः अतः तत्र कर्तृ अभिधानमस्ति एव समानकर्तृकत्व अभिधानात् अनेन सूत्रेण अतः कर्तृ अभिधानमस्ति इति कृत्वा चैत्रः पक्त्वा इत्यस्मिन् स्थले तत्र प्रथम आद्यचैत्रे प्रथमविभक्तेः उपपादनं कर्तुं शक्यते इत्येवम् आद्यचैत्रपदेऽपि इति त्वान्तधातूपस्थाप्य क्रियाकर्तर्यपि इत्यर्थः त्वान्त धातूपस्थाप्य पक्त्वा इति क्त्वान्तधातुः पच धातुः तदुपस्थाप्य क्रिया कर्तर्यपि तत्र प्रथम उपपादयितुं शक्यते अन्यथा नैयायिकमते त्वः केवलतात्पर्यग्राहकत्वेन कर्त्रबोधकत्वात् तेन संख्यायाः अनभिधानाच्च प्रथमा न उपपद्यते नैयायिकमते त्वः नाम तत्र षष्ठी वर्तते तत्र क्त्वप्रत्ययस्येत्यर्थः क्त्व इति न क्त्वाप्रत्ययस्येत्यर्थः केवलतात्पर्यग्राहकत्वं नैयायिकमते स्वीक्रियते तस्य प्रत्ययस्य केवलं तात्पर्यग्राहकत्वमेव स्वीक्रियते अतः तत्र कर्तुः बोधो नास्ति कर्त्रबोधकत्वात् तेन संख्यायाः अनभिधानाच्च कर्तृबोधः अपि नास्ति संख्यायाः बोधोऽपि नास्ति इति कृत्वा तत्र प्रथमा सुतराम् उपपादयितुं न शक्यते नाम यद् अन्यतरत्वं निवेशितम् अन्यतरत्वम् इति निवेश्यापि तत्र श्रमः अस्ति इत्येवं भुङ्क्ते इति तिङात् तद्गतसंख्यायाः अनभिधानात् तृतीयाप्रसङ्गश्च इति बोध्यं तत्र चैत्रः पक्त्वा चैत्रो भुङ्क्ते अस्तु पक्त्वा इत्यत्र बोधो नास्ति भुङ्क्ते इत्यत्र इति चेत् भुङ्क्ते इत्यत्र चैत्रो भुङ्क्ते इति चैत्रगतसंख्यायाः अभिधानमस्ति चेत् पक्त्वा इत्यत्र यः कर्ता तद्गतसंख्यायाः तत्र अभिधानं नास्ति इति कृत्वा चैत्रेण पक्त्वा चैत्रो भुङ्क्ते इत्येवम् आपद्येत भुङ्क्ते इति तिङा तद्गतसंख्यायाः अनभिधानात् तद्गत नाम आद्यचैत्रगतसंख्यायाः यद्यपि अनयोः अभेदः तथापि क्रियाभेदेन क्रियाकर्तृभेदः अस्ति इत्येवम् तृतीयप्रसङ्गः अपि स्यात् तृतीयप्रसङ्गश्च अस्ति कर्माख्याते दोषमुद्भावयति न चेति न चैवं चैत्रेण पक्त्वा चैत्रेण भुज्यते इत्यत्र कथम् इत्येवम् एवं त्वः समानकर्तृकत्वार्थकत्वाश्रयेण प्रथमा समर्थने यदि चैत्रः पक्त्वा चैत्रो भुङ्क्ते इत्यस्मिन् स्थले त्वाप्रत्ययस्य समानकर्तृकत्वं पदार्थविधयशक्यार्थः इत्येवं स्वीकृत्य आद्यचैत्रपदे यदि भवता प्रथमायाः समर्थनं क्रियते चेत् अस्मिन् स्थले का गतिः चैत्रेण पक्त्वा इत्यत्र कथम् उपपाद्यते इति प्रश्नः तत्र निरुक्तकर्माख्यातघटितवाक्ये आत्मनः औपाधिकभेदेन कर्तृत्वकर्मत्वकरणत्वानां स्वीकारात् आत्मानमात्मना वेत्सि अत्र आत्मा एव स्वमेव कर्म स्वमेव करणं स्वमेव कर्ता आत्मानम् आत्मना आत्मा वेत्सि त्वं वेत्सि त्वम् आत्मा इति न त्वम् इति शब्दस्य आत्मैव अर्थः कर्मापि स्वमेव कर्तापि स्वमेव करणमपि स्वमेव तर्हि अत्र इदं कथं घटते कर्ता कर्म करणम् इत्येवं भेदः अपेक्षते प्रकृते इदानीं भेदो नास्ति इदं कथम् उपपादयितुं शक्यते इति चेत् औपाधिकः भेदः तत्र स्वीक्रियते एव आत्मनः औपाधिकभेदेन करणीभूतः आत्मा अन्तःकरण अवच्छिन्नः अनन्तरं कर्मीभूतः शुद्धः इत्येवं किञ्चित् भेदादिकं स्वीकृत्य अनन्तरं ज्ञाता किञ्चित् अवच्छिन्नः इत्येवं स्वीकृत्य औपाधिकभेदमादाय कर्तृत्वकर्मत्वकरणत्वादीनामपि तत्र उपपादनं कर्तुं शक्यते अतः औपाधिकः भेदः अस्ति इति कृत्वा एकस्य कर्तृत्वं कर्मत्वं बाधितम् इति न भवति एकस्य कर्तृत्वं कर्मत्वं करणत्वं सर्वम् उपपादयितुं शक्यते आत्मानमात्मनेति ब्रह्मणः अपि औपाधिकः एव जीवभावः इत्याशयनः अनेन जीवेन
अनेन जीवेन आत्मना अनुप्रविश्य इत्यस्ति। कः ब्रह्म? किम् अनुप्रविशति? ब्रह्मैव। तर्हि ब्रह्मणः जीवेन सह कथं तत्र ब्रह्म कर्ता कर्तृ, जीवः तत्र करणमिदं कथं अनयोरभेदः किल इति चेत् तत्रापि औपाधिकः भेदः स्वीक्रियते एव। ब्रह्मणः अपि औपाधिकः एव जीवभावः इत्येवम्। अतः तत्रापि उपपादनं कर्तुं शक्यते इत्यभिप्रायेण अनेन जीवेन इत्येवम् इदम् उदाहरणम् उक्तम्। अतः तत्र कर्मणि कर्तरि तृतीय इत्येवं क्षन्तव्यः, करणे तृतीय इत्येवम् उपपादयितुं शक्यते। चैत्रेण पक्त्वा चैत्रो भुङ्क्ते इत्यादिषु स्थलेषु उपपादनं कर्तुं शक्यते इत्येवम्। इदानीं पुनः तत्र अभिहितत्वस्य परिष्कारः अत्र निरूप्यते। यद्यपि कर्तुः अभिधानं प्रथमप्रयोजकं, कर्तुः कर्त्रादीनाम् अनभिधानं तृतीयादिप्रयोजकमित्युक्तं, परन्तु तत् सर्वत्र न घटते। सर्वत्र न घटते नाम विशेषतः परिष्कारः अपेक्षते। किमर्थमिति चेत् तत्र पाचकेन गम्यते इति किञ्चित् स्वीक्रियतां। तत्र कृत्प्रत्ययः अप्यस्ति, तिङप्यस्ति। कृत्प्रत्ययेन पाचकेन इत्यत्र कृत्प्रत्ययेन कर्तुरभिधानमस्ति, आख्यातेन कर्तुरभिधानं नास्ति। तत्काले प्रथमा वा तृतीया वा किं स्यात्? तत्र पाचकेन इत्यत्र कृत् नुल् कृत्प्रत्ययेन अभिधानमस्ति इति कृत्वा तत्र तृतीया न स्यात्, अथवा आख्यातेन कर्तुरभिधानं नास्ति इति कृत्वा तृतीया स्यात्। तत्र किम् इत्येवं विशेषतः तत्र जिज्ञासा स्यात्, स्पष्टतया निरूपणं न कृतं स्यात् इत्येवम् आपत्तिः। अतः तत्र परिष्कारः क्रियते। अत एव यद्वृत्तिकारकत्वं स्वान्वयिक्रिया प्रतिपादकेन पदेन वृत्त्या प्रतिपाद्यते तत्त्वं प्रथमाप्रयोजकीभूत अभिहितत्वम् इत्युक्तं भाट्टदीपिकायाम्। अभिहितत्वस्य परिष्कारः क्रियते चेत् तदभावः अनभिहितत्वमिति अनभिहितत्वस्य स्वरूपं ज्ञातुं शक्यते। अतः प्रथमतः अभिहितत्वस्यैव परिष्कारः उच्यते। पूर्वोक्तदोषो चैत्रेण गम्यते इत्यादि स्थले दोषवारणम्। यद्वृत्तिकारकत्वं स्वान्वयिक्रिया प्रतिपादकेन पदेन वृत्त्या प्रतिपाद्यते। यद्वृत्तिकारकत्वं यन्निष्ठं कारकत्वम् इत्यर्थः। यन्निष्ठं कारकत्वं स्वान्वयिक्रिया, स्वं कारकत्वं ग्राह्यं, तादृशकारकत्वस्य अन्वयिनीया क्रिया। यन्निष्ठकारकत्वं यत्र यस्यां क्रियायाम् अन्वेति इत्येवमर्थः। यस्यां क्रियायाम् अन्वेति तादृशक्रियाप्रतिपादकः यः शब्दः, क्रियाप्रतिपादकः कारकत्व अन्वयिनीया क्रिया, तादृशक्रियाप्रतिपादकः यः शब्दः तेन शब्देन वृत्त्या प्रतिपाद्यते। यद्वृत्तिकारकत्वं तादृशकारकत्व अन्वयी क्रियाप्रतिपादकः यः शब्दः तादृशशब्देन यद्वृत्तिकारकत्वं वृत्त्या प्रतिपाद्यते तत्त्वम् एव अभिहितत्वम् इत्येवं वक्तुं शक्यते। इदमेव प्रथमाप्रयोजकं भवति इत्येवम्। तादृशपदादनन्तरं प्रथमप्रयोजकं भवति इति भाट्टदीपिकायाम् उक्तम्। उदाहरणमादाय अत्र उच्यते अस्ति चेदं चैत्रः पचति, ओदनः पच्यते इत्यादौ चैत्रादिवृत्ति कर्तृत्वकर्मत्वादेः निरुक्तक्रियापदेन अभिधानात्। यद्वृत्तिकारकत्वं चैत्रवृत्तिकर्तृत्वरूपं कारकत्वं स्वान्वयिनी क्रिया पचति इत्याख्यातेन बुध्यमाना कृतिरूपिणी क्रिया तत्प्रतिपादकेन पदेन आख्यातेन, कृतिप्रतिपादकः पदमस्ति आख्यातं, तेन पदेन वृत्त्या शक्तिवृत्त्या प्रतिपाद्यते। किं प्रतिपाद्यते? यद्वृत्तिकारकत्वं चैत्रवृत्तिकर्तृत्वरूपं कारकत्वम् आख्यातेन वृत्त्या प्रतिपाद्यते। तत्र कर्तरि लक्षण स्वीक्रियते चेत् कर्तृत्वमपि बुध्यते। तस्मात्
न वृत्त्या नाम लक्षणे इति क्षन्तव्यः मया शक्त्या इत्युक्तं क्षन्तव्यः तत्र तादृशपदेन आख्यातेन वृत्त्या लक्षणया कर्तृत्वं यद्वृत्तिकारकत्वं चैत्रवृत्तिकर्तृत्वं लक्षणया बुध्यते कर्तरिलक्षणा चेत् कर्तृत्वमपि बुध्यते इत्यभिप्रायः लक्षणया प्रतिपाद्यते तत्त्वं तादृशचैत्रत्वमेव अभेयतत्वम् यद् वृत्तिकारकत्वं चैत्रवृत्तिकारकत्वं तच्छब्देन चैत्रः स्वीक्रियते तादृशचैत्रत्वमेव अभेयतत्वं तस्मात् चैत्रपदादनन्तरं तत्र प्रथमा भवति प्रथमा प्रयोजकीभूतम् अभेयतत्वम् उक्तं तस्मात् चैत्रस्य अभेयतत्वमस्ति इति कृत्वा तत्र प्रथमा उपपादयितुं शक्यते इति भावः अनन्तरं कर्तरिप्रयोगे निरूपणं कृतम् इदानीं कर्मणि प्रयोगे उच्यते ओदनः पच्यते इत्यादौ तत्र पच्यते इत्यनेन कर्मणः अभिधानमस्ति लक्षणया अभिधानमस्ति इति स्थितिः तच्च कर्मत्वम् ओदनवृत्ति तस्मात् यच्छब्देन ओदनः यद्वृत्ति ओदनवृत्तिकारकत्वं कर्मत्वरूपं कारकत्वं स्वान्वयिक्रिया स्वम् ओदनवृत्तिकर्मत्वं तदन्वयिनीक्रिया पच्यते इत्यत्र आख्यातेन बुध्यमाना कृतिः तादृशक्रियाप्रतिपादकशब्दः अस्ति आख्यातम् तेन शब्देन वृत्त्या लक्षणया कर्मत्वं प्रतिपाद्यते किन्निष्ठं कर्मत्वं प्रतिपाद्यते ओदननिष्ठकर्मत्वं प्रतिपाद्यते लक्षणया नाम कर्मलक्षणया बुध्यते चेत् कर्मत्वमपि बुध्यते इति तत्त्वम् अतः ओदनत्वम् ओदनत्वम् अभिहितत्वं प्रकृतस्थले नाम तत्त्वं नाम ओदनवृत्तिकर्मत्वम् अभिहितम् इत्येवम् अपि वक्तुं शक्यते पूर्वमपि चैत्रत्वम् अभिहितम् इत्यपेक्षया चैत्रवृत्तिकर्तृत्वम् अभिहितम् अत्र ओदनवृत्तिकर्मत्वम् अभिहितम् इत्येवम् इत्यादौ चैत्रादिवृत्तिकर्तृत्वकर्मत्वादेः निरुक्तक्रियापदेन आख्यातेन अभिधानं वक्तुं शक्यते तच्छब्देन चैत्रः स्वीकृतः इति न यच्छब्देन चैत्रः स्वीकृतः इति कृत्वा तत्त्वमिति मया चैत्रत्वम् इत्युक्तं परन्तु चैत्रे कर्तृत्वमप्यस्ति इति कृत्वा कर्तृत्वम् अपि अभिहितत्वमित्येवं वक्तुं शक्यते कर्तृत्वम् अभिहितमित्याद्यपि वक्तुं शक्यते कर्तृत्वम् अभिहितत्वं नाम कर्ता अभिहितः अत्र ओदन यच्छब्देन ओदनः स्वीकृतः पुनः तत्त्वम् इत्यत्र तच्छब्देन ओदनः स्वीक्रियते तत्त्वं नाम कर्मत्वम् ओदनवृत्तिकर्मत्वं नाम कर्मत्वम् अभिहितत्वम् इति भवति तन् नाम कर्म अभिहितम् इत्येवं वक्तुं शक्यते इत्येवम् अभिप्रायेण कर्तृत्वकर्मत्वादेः अभिधानम् अत्र मया प्रतिपादयितुं शक्यते तेषु स्थलेषु अयं विचारः किमर्थम् आरब्धः परिष्कारः इति चेत् पाचकेन गम्यते इत्यस्मिन् स्थले अनुपपत्तिरासीत् किमर्थं तत्र पाचकेन इत्यत्र नुल् प्रत्ययेन कर्तुः अभिधानमस्ति इति कृत्वा प्रथमपाचकः इति प्रथम स्याद्वा अथवा गम्यते इत्यत्र कर्तुरनभिधानमस्ति इति कृत्वा तृतीया स्याद्वा इति तत्र कर्तुरभिधानमित्युच्यते चेत् अत्र उभयथापि एकेन कृत् प्रत्ययेन अभिधानमस्ति तिङ् प्रत्ययेन अनभिधानमस्ति तर्हि किं स्यादिति जिज्ञासायाम् इदमारब्धं तत्र समन्वयः प्रदर्श्यते इत्यादौ च ऋतुपात्तस्य पुरुषस्य गमनक्रियया एव अन्वयः न तु पाकक्रियया प्रथमं तस्याः एव तस्मिन् अन्वयात् इदानीं पाचकेन गम्यते इत्यस्मिन् स्थले यद्वृत्तिकारकत्वं पाचकवृत्तिकारकत्वं कर्तृत्वरूपं कारकत्वं कृदुप नाम तत्र को अन्वयति इति चेत् गमनक्रियया एव अन्वयः गमनक्रिया नाम गमनानुकूलकृतिः इत्यर्थः गम्यते इत्यत्र आख्यातेन बुध्यमाना या कृतिः तत्रैव पाचकनिष्ठकरणत्वस्य न कर्तृत्वस्य अन्वयः करणत्वमिति उक्तं मया कर्तृत्वमिति वक्तव्यमासीत् पाचकनिष्ठं यत् कर्तृत्वं तस्य को अन्वयः गमनक्रिया नाम गमनानुकूलकृतिः आख्यातेन बुध्यमाना तत्रैव अन्वयः न तु पाककृतौ तत्र पाचकः इत्यत्रापि कृतिरस्ति पाकानुकूलकृतिः इति अस्ति नुल् प्रत्ययस्थले तत्र अन्वयः नास्ति पुरुषस्य अत्र किमर्थम् इति चेत् प्रथमं तस्याः एव तस्मिन् अन्वयात् यतोहि अत्र पाक
एव पुरुषे अन्वेति। यतोहि पाचकः पाककर्ता पाकानुकूलकृतिमान् इत्येवं। तर्हि पाकः एव कृतौ अन्वेति तादृशी कृतिरेव पुरुषे अन्वेति इति स्थितिः। अतः प्रथमं तस्याः क्रियायाः पाकक्रियायाः पाककृतेः पाकक्रियायाः को अन्वयः अस्ति? तस्मिन्नेव अन्वयात्। तस्मिन् नाम पुरुषे अन्वयः अस्ति। नुल् प्रत्ययेन बुध्यमानः यः विशेष्यविधया बुध्यमानः यः पुरुषः तत्र पाकक्रिया अन्वेति इति कृत्वा अयं पुनस्तत्र अन्वेतुं कथं प्रभवति इत्येवम्। अतः अयं पुरुषः क्व अन्वेति? गम्यते इत्यत्र गमनानुकूलकृतव्येव अन्वेति इत्येवम्। एतादृशनिरूपणेन किं द्योत्यते इति चेत् पाचकवृत्तिकारकत्वं यद्वृत्ति पाचकवृत्तिकारकत्वं कर्तृत्वरूपं कारकत्वं स्वान्वयिनी क्रिया इत्यंशः। अत्र स्वान्वयिनी क्रिया का इति निर्णयः अत्र उक्तः अस्ति। सम्यगस्ति। पुरुषस्य गमनक्रियया एव अन्वयः नाम स्वान्वयी क्रिया का अन्वयिनी क्रिया का इत्यंशः अत्र निरूपितः। तर्हि यद्वृत्तिकारकत्वं पाचकवृत्तिकर्तृत्वरूपं कारकत्वं तत् स्वान्वयिनी क्रिया का क्रिया गमनानुकूला कृतिः तत्प्रतिपादकं पदम् आख्यातं तेन आख्यातेन लक्षणया प्रतिपाद्यते इति न भवति। स्वं पाचकः स्वं नाम यद्वृत्ति इत्यत्र यच्छब्देन पाचकः तद्वृत्तिकारकत्वं कर्तृत्वं तत् स्वान्वयिनी क्रिया गमनानुकूला कृतिरेव ग्राह्य तादृशक्रियाप्रतिपादकं पदं तत्र आख्यातं तेन आख्यातेन वृत्त्या प्रतिपाद्यते इति नास्ति। अतः तत्त्वम् अभिहितत्वम् इति न घटते। तर्हि अभिहितत्वाभावः अस्ति। कर्तृत्वस्य अभिहितत्वं नास्ति, कर्तुः अभिधानं नास्ति इति कृत्वा तत्र तृतीया उपपादयितुं शक्यते। तृतीया एव भवति, प्रथमा न भवति। यद्यपि पाचकः इति पदेन पाचकमिति इत्यनेन पदेन तत्र कर्तुरभिधानमस्ति। तत्र कर्तुरभिधानमस्ति चेदपि अत्र अयं यः पुरुषः पाककर्ता सः पाकक्रियायां नान्वेति। यदि पाकक्रियायाम् अन्वितः स्यात् तर्हि तत्र कर्तुरभिधानमस्ति इति कृत्वा प्रथमा स्यादपि, परन्तु अयं पाकक्रियायाम् अन्वेतुमेव न प्रभवति। किमर्थं? पाकक्रिया एव पुरुषे अन्वेति इति स्थितिः। तस्मात् अत्र स्वान्वयिनी क्रिया इत्यनेन उपात्ता क्रिया एव ग्राह्या। तत्र तु कर्तृत्वस्य अभिधानं नास्ति, यतोहि इदं कर्माख्यातमस्ति इति कृत्वा। अतः तत्र अभिहितत्वं न घटते, तस्मात् अनभिहितत्वमस्ति। अतः प्रथमा नैव भवति पाचकेन इत्यत्र तृतीया एव भवति। तत्र नुल् प्रत्ययेन कर्तुरभिधानमस्ति इति कृत्वा प्रथमापि स्यादिति यद्दूषणं तदिदानीं नैव घटते। स्वान्वयिनी क्रिया इत्यनेनैव अयं सर्वोऽप्यंशः वारयितुं शक्यते, अपेक्षितः अंशः प्रतिपादयितुं शक्यते इत्येवम् अत्र निरूपणं कृतम्। इदानीं अयं यः परिष्कारः अस्ति तादृशपरिष्कारसम्बन्धित्वेन इतोपि विचार्यते। अन्वयश्च अत्र स्वान्वयिनी क्रिया इत्यत्र अनुयोगिनी क्रिया इत्यर्थः। अन्वयी नाम अन्वय अनुयोगिनी इत्यर्थः। तत्र अन्वयः कस्य शाब्दबोधस्य सम्बन्धी ग्राह्यः इति विचारः क्रियते। अन्वयश्च अत्र प्राथमिकशाब्दबोधविषयीभूतः एव विवक्षितः। तत्र प्राथमिकः यः शाब्दबोधः तादृशशाब्दबोधे यः विषयीभूतः अन्वयः स एव अत्र विवक्षितः इत्येवम्। न तु पारष्ठिकबोधीय अन्वयः, सः न ग्राह्यः। प्राथमिकबोधसम्बन्धी एव अन्वयः। अत्र स्वान्वयिनी क्रिया इत्यत्र तादृश यद्वृत्तिकारकत्वं स्वान्वयी प्राथमिकबोधसम्बन्धी अन्वयः। प्राथमिकबोधसम्बन्धी यः स्वान्वयः तदनुयोगिनी या क्रिया इत्येवं तत्र निरूपणीयं भवति। किमर्थमेवमुच्यते? परिष्कारः किमर्थम् इति चेत् तेन औदुम्बरो यूपो भवति स्वर्गकामो यजेत इत्यादौ यूपस्वर्गादीनां प्रथमया कर्मत्वादिलक्षणायामपि प्राथमिकयूपकर्तृकभवनाश्रयत्वादिशाब्दबोधे कर्तृत्वस्य उक्तत्वात् प्रथमोपपत्तिः।
यद्येवं एवं यस्मात् निरूपणं कृतं तस्माद् औदुम्बरो यूपो भवति इत्यत्र यूपपदादनन्तरं प्रथमा उपपादयितुं शक्यते। स्वर्गकामो यजेत इत्यत्र स्वर्गकामशब्दादनन्तरम् अपि प्रथमा सुष्ठु उपपादयितुं शक्यते इत्यर्थः। यदि प्राथमिकशाब्दबोधविषयीभूतः अन्वयः इति यदि न स्वीक्रियते, पारष्टिकविवक्षितः तात्पर्यविषयीभूतः बोधः इत्येव यदि गृह्येत, तर्हि तात्पर्यविषयीभूतः बोधः कः औदुम्बरो यूपो भवति इत्यस्मिन् स्थले इति चेत् यूपं भावयेदित्येव औदुम्बरेण यूपं भावयेदिति तात्पर्यविषयीभूतः बोधः सम्यगस्ति। तत्र तावत् यूपस्य कर्मत्वमेव वर्तते, कर्तृत्वं नास्ति। यूपस्य कर्मत्वमेव अस्ति। अनन्तरं स्वर्गकामः यजेत इत्यस्मिन् स्थले तात्पर्यविषयीभूतः बोधः कः इति चेत् स्वर्गं भावयेत्, स्वर्गं यागेन भावयेदित्येव तत्र तात्पर्यविषयीभूतः बोधः। तत्र तात्पर्यविषयीभूतबोधसम्बन्धिनी सम्बन्धी यः अन्वयः नाम बोधविषयीभूतः यः अन्वयः इति यदि स्वीक्रियते, तत्र यद्वृत्ति तत्र यूपपदस्य प्रथम उपपादनीय। तात्पर्यविषयीभूतः बोधः यथा यः कश्चन भवतु, वेदवाक्ये तु यूपः इत्यत्र प्रथमा श्रूयते, स्वर्गकामः इत्यत्रापि प्रथमा श्रूयते, सा च प्रथमा उपपादनीया। तदुपपादयितुं न शक्यते मीमांसकेन यतोहि तात्पर्यविषयीभूतबोधे अत्र कर्तृत्वं नैव प्रतीयते, कर्मत्वमेव प्रतीयते। अतः यद्वृत्ति यूपवृत्ति कारकत्वं किं कारकत्वं कर्मत्वं स्वान्वयी क्रिया भवति इति क्रिया तत्र अन्वेति इति कृत्वा तस्यां क्रियायाम् अन्वेति इति तादृशक्रियाप्रतिपादकं पदं कर्त्राख्यातं तत्र वृत्त्या न प्रतिपाद्यते इति कृत्वा अत्र प्रथमा न स्यात्। यूपः इत्यत्र प्रथमा न स्यात् वेदे। स्वर्गकामो यजेत अत्र यद्वृत्तिकारकत्वं स्वर्गकामनिष्ठं कर्तृत्वम् अत्र नैव बुध्यते। यतो हि यागानुकूल अत्र स्वर्गकामनिष्ठं कर्तृत्वमित्येव नास्ति किल। यद्यपि यजेत इत्यत्र कर्तृत्वम् अभिधीयते, तत् स्वर्गकामनिष्ठमेव अस्ति, परन्तु स्वर्गकामशब्दस्य स्वर्गे लक्षणा स्वीकृता। अतः स्वर्गकामनिष्ठं कर्तृत्वं स्वान्वयिनी क्रिया अन्वयः एव नास्ति। स्वर्गकामनिष्ठकर्तृत्वस्य अस्यां क्रियायाम् अन्वयः एव नास्ति, यतोहि प्रथमायाः कर्मत्वे लक्षणा स्वीकृता, स्वर्गकामशब्दस्य स्वर्गे लक्षणा स्वीकृता, स्वर्गनिष्ठं कर्मत्वम् इत्येवमस्ति अत्र। अतः कर्तृत्वस्य अन्वयः एव नास्ति। अतः तत्र स्वर्गकामशब्दात् प्रथमा न स्यात् इति एवम् आपत्तिः इदानीं नास्ति, यतोहि अन्वयः प्राथमिकशाब्दबोधीयः एव ग्राह्यः इति निर्बन्धः कृतः अस्ति। तेन तत् वारणं कर्तुं शक्यते। कथम्? यद्यपि तत्र तात्पर्यविषयीभूते बोधे यूपस्य कर्मत्वं स्वर्गकामशब्द लक्ष्य स्वर्गस्यापि कर्मत्वम् उभयत्र प्रथमायाः कर्मत्वे लक्षणा स्वीक्रियते इति भवतु नाम तथा तात्पर्यविषयीभूते बोधे, परन्तु प्राथमिकबोधे तावत् यूपस्य कर्तृत्वेनैव अन्वयः स्वीक्रियते, यतोहि अन्वयः न बाधितः। अतः अन्वयः यत्र न बाधितः तस्मिन् स्थले शक्यार्थमादायैव प्रथमतः बोधः उपपाद्यते, तदुत्तरकाले तात्पर्यविषयीभूतः बोधः उन्नीयते इत्येवं स्थितिः। अतः अत्र अन्वय अनुपपत्तिरिति नास्ति। तस्मात् प्राथमिकबोधानुरोधेन यूपः कर्तृत्वेन तत्र कृतो वन्येते इति वक्तव्यम्। आश्रयत्वरूपं कर्तृत्वम् अस्ति, यूपनिष्ठं भवनाश्रयत्वम् इत्येवं तत्र आश्रयत्वं रूपं कर्तृत्वम् अस्ति। अतः यद्वृत्ति यूपवृत्ति कारकत्वम् आश्रयत्वरूपं कर्तृत्वं तत् स्वान्वयिनी क्रिया। अत्र अन्वयः प्राथमिकशाब्दबोधीयः अन्वयः स्वस्य प्राथमिकशाब्दबोध अन्वय अनुयोगिनीया क्रिया इति का क्रिया आख्यातोपात्ता आख्यातोपात्तं यद् आश्रयत्वरूपं यदस्ति तत् अत्र भावना इत्यनेन क्रिया नाम आख्यातेन आश्रयत्वं लक्ष्यते, सापि एका क्रिया इति स्वीक्रियते मीमांसकैः। तादृशक्रियाप्रतिपादकं पदम् आख्यातं तेन वृत्त्या प्रतिपाद्यते।
अत्र लक्षणया कर्तृत्वं यूपवृत्तिकर्तृत्वं प्रतिपाद्यते इति कृत्वा यूपकर्तुः यूपात्मकस्य कर्तुः अभेतत्वमस्ति इति तत्र प्रथम उपपादयितुं शक्यते इत्येवम्। एवं सर्गकामो यजेते इत्यस्मिन्नपि स्थले तत्र स्वर्गकाम यद्वृत्ति यद् शब्देन सर्गकामः तद्वृत्ति कर्तृत्वं कारकत्वं नाम कर्तृत्वं स्वान्वयिनी क्रिया नाम स्वस्य प्राथमिकबोध अन्वय अनुयोगिनी क्रिया तत्र यजेत इति प्राथमिकबोधे स्वर्गकामः कर्तृत्वेनैव तत्र कृतो अन्वेति स्वर्गकामसमवेता कृतिः स्वर्गकामकर्तृका कृतिः इत्येवम्। अतः स्वर्गकामनिष्ठकर्तृत्व अन्वय शाब्दबोधीय अन्वय अनुयोगिनी या क्रिया आख्यातोपात्ता कृतिः तत् प्रतिपादकं पदमाख्यातं तेन आख्यातेन वृत्त्या कर्तृत्वं प्रतिपाद्यते इति कृत्वा स्वर्गकाम पदार्थस्य नाम कर्तुः अभिहितत्वं वक्तुं शक्यते। तस्मात् स्वर्गकामपदात् अनन्तरं प्रथम सुलभतया उपपादयितुं शक्यते इत्येवम्। इत्यादौ यूपस्वर्गादीनां प्रथमया कर्मत्वादिलक्षणायामपि प्रथमया नाम प्रथमा विभक्त्या यूपः इत्यत्र प्रथमा विभक्त्या कर्मत्वं लक्ष्यते स्वर्गकामः इत्यत्र प्रथमा विभक्त्यापि कर्मत्वं लक्ष्यते इति। कर्मत्वादिलक्षणायामपि यद्यपि लक्षणा स्वीक्रियते चेदपि प्राथमिकयूपकर्तृकभवनाश्रयत्वादिशाब्दबोधे कर्तृत्वस्य उक्तत्वात् प्रथमोपपत्तिः। अस्माभिस्तु बोधविषयीभूतः अन्वयः एव स्वीक्रियते इत्युक्तम्। तस्मात् प्राथमिकबोधे तु यूपकर्तृकभवनाश्रयत्वादिशाब्दबोधे प्राथमिकशाब्दबोधः कः यूपकर्तृकभवनाश्रयत्वम् इत्येवम्। औदुम्बरकर्तृक यूपकर्तृकभवनाश्रयत्वं स्वर्गकामकर्तृक याग याग यागकर्णिककृतिः इत्येवं। स्वर्गकामकर्तृका यागानुकूलकृतिः विधि प्रयुक्ता इत्येवं बोधो भवति प्राथमिकबोधो भवति। तादृशप्राथमिकशाब्दबोधे कर्तृत्वस्य उक्तत्वात् भवतीत्याख्यातेन यजेते इत्याख्यातेन च कर्तृत्वस्य यूपनिष्ठ स्वर्गकामनिष्ठ कर्तृत्वस्य च तत्र उक्तत्वात् तादृश यूपस्वर्गकामवाचकपदादनन्तरं प्रथम उपपादयितुं शक्यते उक्तत्वात् प्रथमोपपत्तिः इत्येवं। न च तत्र प्रमाणाभावः प्राथमिकशाब्दबोधः कश्चन अस्ति तदुत्तरकाले तात्पर्यविषयीभूतः बोधः इत्यत्र इति किमर्थमुच्यते प्रथमतः एव वक्तुः तात्पर्यं ज्ञातं पदार्थोपस्थितिकाले एव वक्ता वक्तुः विवक्षितः अर्थः ज्ञायते चेत् तत्र प्राथमिकः शाब्दबोधः एव तात्पर्यविषयीभूतः बोधः भवितुमर्हति तात्पर्यविषयकबोधः भवितुमर्हति। तत्र पुनः प्राथमिकबोधः अन्यादृशः तात्पर्यविषयीभूतः बोधः अन्यादृशः विषयीभूतो नाम इति तथा तात्पर्यविषयविषयकः बोधः अन्यादृशः इति किमर्थं तत्र तथा एवं स्वीक्रियते अन्यादृशो नाम अन्य कालान्तरे इत्येवं किमर्थं स्वीक्रियते पदार्थोपस्थितिकाले वक्तुस्तात्पर्यं ज्ञातं चेत् प्राथमिकबोधः एव तात्पर्यविषयीभूतः बोधः भवतु इत्येवं तत्र प्रश्नः। न च तत्र प्रमाणं प्राथमिकबोधः इत्यादि स्वीक्रियते इत्यत्र किञ्चित् प्रमाणं नास्ति किल प्रथमतः एव स्वर्गकर्मिका यागकर्णिका कृतिरिति बुध्यते इत्येवं यूपकर्मिकम् इत्यादि प्रथमतः एव बुध्यते इत्येवं चेत् तथा सति पुनः अत्र स्वर्गकामशब्दादनन्तरं प्रथम उपपादयितुं न शक्यते किमर्थम् इति पूर्वमेव निरूपितं तात्पर्यविषयीभूतबोधः इति स्वीक्रियते प्रथमया कर्मत्वमेव बुध्यते तत् कर्मत्वं बुध्यते चेत् तत्र तादृश अन्वयी क्रिया प्रतिपादिकेन तन्न वृत्त्या प्रतिपाद्यते इति प्रथमा न स्यात् प्रथमा एव अनुपपन्ना स्यात् इत्येवम् आपत्तिं मनसि निधाय प्राथमिकशाब्दबोधे एव किञ्चित् प्रमाणं नास्ति इति प्रश्नः तत्र उच्यते। तथात्वे धर्मिज्ञान अभावेन वैयर्थ्यप्रतिसन्धानाभावात् तात्पर्यज्ञानाभावेन लक्षणानुपपत्तेः यदि प्राथमिकशाब्दबोधः एव न स्वीकृतः तथात्वे धर्मिज्ञानमेव नास्ति। धर्मिज्ञानं नाम तत्र कथमुच्यते स्वर्गकामशब्देन प्रथमतः स्वर्गविषयककामनावान् पुरुषः अवगम्यते स्वर्गविषयककामनावान् पुरुषकर्तृकयागः
तदधिकारी अधिकारिकः यागः। अयं यागः कीदृशः? स्वर्गकाम अधिकारिकः अस्ति। तादृश अधिकारसम्बन्धी यागः अस्ति इत्येवम्। तदुत्तरकाले यस्य कामना अस्ति सः अधिक्रियते इत्येवम् अर्थतः अपि ज्ञातुं शक्यते। यस्य इच्छा यस्य स्वर्गे इच्छा अस्ति सः अधिक्रियते इत्येवमेव वक्तुं शक्यते। तत्र त्रैवर्णिकपरत्वं तु अर्थतः एव गम्यते। अनेन शब्देन तु त्रैवर्णिकत्वम् इत्यादि न प्रतीयते। तस्मात् यस्य इच्छा अस्ति यश्च त्रैवर्णिकः अर्थतः इदम् अवगम्यते। अतः स्वर्गकामशब्दस्य का अपेक्षा? अधिकारिपरत्वेन अपेक्षा नास्ति इत्येवं वैयर्थ्यं प्रतिसन्धीयते। प्रथमतः धर्मिज्ञानं भवति। धर्मिज्ञानं नाम अधिकारिज्ञानं। स्वर्गकामः इति पुरुषस्य ज्ञानं भवति। पुरुषज्ञानादनन्तरम् इदं किमर्थं? पुरुषस्य का अपेक्षा अस्ति? पुरुषस्तु तादृश इच्छावान् अस्ति। तर्हि इच्छावतः सर्वस्यापि तत्र यागे कर्तृत्वं अस्माभिरर्थतः अपि साधयितुं शक्यते। तस्मात् तद् व्यर्थम्। अतः वैयर्थ्यं प्रतिसन्धीयते। वैयर्थ्य अनुसन्धानं भवति। वैयर्थ्य अनुसन्धानादनन्तरम् अस्माभिः तर्हि लक्षणया स्वर्गे स्वर्गबोधकत्वं भवतु। स्वर्गकामप्रातिपदिकस्य स्वर्गे लक्षणा प्रथमायाः कर्मत्वे लक्षणा इत्येवं स्वीक्रियते इति स्थितिः। प्रथमतः अधिकारिणः बोधो भवति। स्वर्गकामकर्तृका कृतिः इति बोधो भवति। तदुत्तरकाले अपेक्षा का इति वैयर्थ्यम् अनुसन्धीयते। वैयर्थ्यान् अनन्तरं लक्षणया अत्र स्वर्गकामशब्दस्य स्वर्गे लक्षणा प्रथमायाः कर्मत्वे लक्षण इत्येवं स्वीक्रियते। तर्हि लक्षणायाः पूर्वं वैयर्थ्यप्रतिसन्धानमस्ति। वैयर्थ्यप्रतिसन्धानात् पूर्वं धर्मिज्ञानमस्ति। धर्मिज्ञानमस्ति चेदेव वैयर्थ्यप्रतिसन्धानं भवति। तदस्ति चेदेव लक्षणा स्वीकर्तुं शक्यते इत्येवमस्ति स्थितिः। अतः प्राथमिकबोधः अङ्गीकार्यः। किमर्थं? धर्मिज्ञानम् अपेक्षते। लक्षणापर्यन्तं गन्तव्यं चेत् धर्मिज्ञानम् अपेक्षते। यदि प्राथमिकः बोधः नैव स्वीकृतः तथा सति धर्मिज्ञानमेव नास्ति, स्वर्गकामः इत्यधिकारिज्ञानमेव नास्ति, अधिकारिणः ज्ञानमेव यदि नास्ति तर्हि वैयर्थ्यं कथं प्रतिसन्धीयते? इदम् अनर्थकम् इत्येवं कथं प्रतिसन्धीयते? वैयर्थ्यप्रतिसन्धानमेव न भवति। यतोहि अधिकारी पुरुषस्य ज्ञानमेव भवतां न जातं। पुरुषज्ञानमेव न जातं चेत् पुरुषस्य बोधः अनेन जायमानः व्यर्थः इत्येवमपि न भवति। तादृशवैयर्थ्यप्रतिसन्धानम् एव यदि नास्ति तर्हि तात्पर्यज्ञानमपि नास्ति इति कृत्वा लक्षण एव न स्यात्। वैयर्थ्यं प्रतिसन्धीयते चेत् अन्यस्मिन् अंशे तात्पर्यम्, अस्मिन् अंशे व्यर्थता अस्ति तर्हि अन्यस्मिन् अंशे तात्पर्यमिति प्राप्ताप्राप्तविवेकन्यायेन उन्नेतुं शक्यते। तात्पर्यज्ञानं नाम प्राप्ताप्राप्तविवेकः। तर्हि तादृशवैयर्थ्यप्रतिसन्धानमेव नास्ति चेत् तात्पर्यज्ञानमपि तत्र अपेक्षा न स्यादिति कृत्वा लक्षणापि तत्र न भवति इत्येवं लक्षणा स्वर्गकामशब्दस्य स्वर्गे लक्षणापि न स्यात्। प्रथमायाः कर्मत्वे लक्षणापि इति भवद्भिः लाक्षणिकः बोधः एव प्राथमिकः यदि उच्यते तद् उपपादयितुमेव न शक्यते। अतः यदि लाक्षणिकः बोधः भवता उपपादनीयः तर्हि धर्मिज्ञानं पूर्वं सम्पादनीयं। वैयर्थ्ये प्रतिसन्धानं कर्तव्यं। तात्पर्यानुपपत्तिरुन्नेय तदुत्तरकाले तत्र लक्षणा स्वीकर्तुं शक्यते। यदि प्राथमिकशाब्दबोधः नैव निरूप्यते धर्मिज्ञानमेव न भवति, वैयर्थ्यप्रतिसन्धानं न भवति, तात्पर्य अनुपपत्तिग्रहः अपि नास्ति, लक्षणापि न सिद्ध्येत् इत्येवम् आपत्तिरस्ति। अतः प्राथमिकशाब्दबोधः ग्राह्यः एव इत्यभिप्रायः अस्ति। इत्येवम् अत्र निरूपणं कृतम्। अभितत्त्वस्य परिष्कारः कृतः। तदुत्तरकाले व्याख्यानं तद् अग्रिमकक्षायां भवतु। नमस्कारः।